अभिवादये, अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य पेपरहवा अवशेषाणाम् अन्ताराष्ट्रियां प्रदर्शनीम् उद्घाटयेत्। भगवता बुद्धेन सम्बद्धाः सांस्कृतिकरिक्थभूताः सन्ति एते अवशेषाः। अमित शाहः अद्य कुर्यात् अण्डमान निकोबार इत्याख्यस्य केन्द्रशासितप्रदेशस्य यात्राम्। गृहमन्त्रालयस्य परामर्शदातृसमितेः उपवेशने कुर्यात् असौ सहभागिताम्। अनेकासां विकासपरियोजनानाम् असौ कुर्यात् उद्घाटनं शिलान्यासं च। यमन इत्यत्र सौदी अरब देशेन कृतं वायवीयम् आक्रमणं। UAE इत्येतस्य समर्थकबलेभ्यः सप्तानां योद्धॄणाम् अभवत् मृत्युः। 20 सन्ति व्रणिताः। तावत् क्षेत्रे उत्पन्ना अतिगभीरा संघर्षस्थितिः। समग्रे अपि उत्तरभारते शीतप्रकोपः अनुभूयमानः। अद्य तावत् दिल्ली, हरियाणा, पञ्जाब, चण्डीगढ इत्येतेषु स्थानेषु घननिहारार्थमस्ति रक्तवर्णीया सञ्चेतना। हिमाचलप्रदेशे, उत्तराखण्डे च तुषारस्थितिः अनुमीयमाना। भारतीय महिला हॉकी दलं नूतनं मुख्यप्रशिक्षकं प्राप्नोत्। नीदरलैंड देशीयः सोड मारिने इत्यसौ द्वितीयवारं भारतीयदले युक्तः जातः। प्रथमकार्यकालावधौ अपि भारतीयदलेन कृतमासीत् ऐतिहासिकं प्रदर्शनम्। सम्प्रति वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेंद्र मोदी नवदिल्ली स्थिते रायपिथौरा सांस्कृतिक परिसरे भगवता बुद्धेन सम्बद्धानां पवित्राणाम् अवशेषाणाम् अन्ताराष्ट्रियायाः प्रदर्शन्याः उद्घाटनं कुर्यात्। एतस्याः प्रदर्शन्याः शीर्षकं द लाइट एंड द लोटस रेलिक्स ऑफ द अवेकेन्ड वन इति अस्ति। एषा प्रदर्शनी एतदर्थं विशिष्टा भवेत् यतः बहुकालानन्तरं स्वदेशं प्रति आनीताः पेपरहवा इति अवशेषाः प्रथमवारं सामान्यजनतायै प्रदर्शिताः भवेयुः। 98-अष्टादशशततमवर्षे अन्विष्टाः भगवता बुद्धेन साक्षात् सम्बद्धाः एते ज्ञाताः सर्वथा प्राचीनाः अवशेषाः सन्ति। प्रदर्शिनी एषा भगवतः बुद्धस्य शिक्षाभिः सह भारतस्य विशिष्टां सभ्यतागतां सम्पृक्तिम् अथ देशस्य आध्यात्मिकरिक्थानां संरक्षणं प्रति प्रशासनस्य प्रतिबद्धतां प्रदर्शयति इति। केंद्रीय गृह सहकारिता मंत्री अमित शाह अद्य अंडमान निकोबार इत्यस्य केन्द्रशासितप्रदेशस्य यात्रायां भवेत्। तावत् तत्र हि असौ अनेकेषु कार्यक्रमेषु सहभागितां समाचरेत्। सर्वप्रथमम् अमित शाहः गृहमन्त्रालयस्य परामर्शदातृसमित्याः उपवेशने सहभागं कुर्यात्। एतस्य अनन्तरं गृहमन्त्री श्रीविजयपुरस्थे ITF फील्ड्स इत्यत्र नवीनायां न्यायसंहितायाम् आधृतायाः प्रदर्शिन्याः उद्घाटनमपि कुर्यात्। भारतीय रेल विभागीय इतिहासे नूतनः अध्यायः युक्तः जातः। बुलेट ट्रेन इत्येतस्यां परियोजनायां विशिष्टा उपलब्धिः अधिगता। मुम्बै अहमदाबाद बुलेट ट्रेन इत्येतस्यां परियोजना सम्बद्धा एषा विशिष्टा वार्ता समधिगता। रेलमन्त्री अश्विनी वैष्णवः पालघर इत्यत्र आयोजिते हाई स्पीड टनल ब्रेक थ्रू इत्याख्ये कार्यक्रमे अध्यन्तर्जालं सम्मिलितः जातः। एतावता महाराष्ट्रे आहत्य 7 संख्याकासु पर्वतक्षेत्रीयगुहासु पालघर स्थितायाः MT5 इत्येतस्याः कार्यं पूर्णतां गतम्। एषा पर्वतगता गुहा एतस्यां श्रृङ्खलायां सर्वतः दीर्घा अस्ति। अश्विनी वैष्णवः दृश्यश्रव्यमाध्यमेन कार्यक्रमम् एतं सम्बोधितवान् अथ एतत् कार्यं विशिष्टं महत्त्वयुतं च संसूचितवान्। बुलेट ट्रेन के प्रोजेक्ट में बहुत बड़ा एक माइलस्टोन अचीव हुआ है। ये माइलस्टोन है माउंटेन टनल 5 का ब्रेक थ्रू। टोटल बुलेट ट्रेन प्रोजेक्ट में 7 टनल्स हैं, माउंटेन टनल्स, और एक अंडर सी टनल। रेलमन्त्री तत्रैव उक्तवान् यत् प्रधानमन्त्रिणः मोदिनः मार्गदर्शने वयं सर्वदा
एव गुणवत्तायाः प्रविधेः च नूतनानि मानकानि स्थापितवन्तः। असौ कथितवान् यत् बुलेट् इत्याख्यं द्रुतगामि रेलयानं मध्यमवर्गीयाणां यात्रां सुविधायुतां कुर्यात् इति। तो प्रधानमंत्री जी का हमेशा एक बड़ा इसमें गाइडेंस ये था कि हमें नए काम करने का नया तरीका इससे सीखना है और क्वालिटी और टेक्नोलॉजी का एक नया पैरामीटर सेट करना है, एक नया पैमाना सेट करना है। इस प्रोजेक्ट की ये बहुत बड़ा एक फैक्टर है। केंद्रीय कृषि कृषक कल्याण मंत्री शिवराज सिंह चौहानः महाराष्ट्र राज्यस्य यात्रायामस्ति। अत्रान्तरे असौ नासिकस्थितस्य त्र्यम्बकेश्वर ज्योतिर्लिङ्गस्य दर्शनं कृतवान्। दर्शनस्य अनन्तरं शिवराज सिंह चौहानः यशवन्तराव चव्हाण महाराष्ट्र मुक्त विद्यापीठे कृषकैः समं संवादमपि समाचरितवान्। एतस्मिन् अवसरे अनेन कथितं यत् प्रशासनं कृषकाणां कल्याणार्थं नैकासु कल्याणकारी योजनासु कार्याणि सम्पादयति इति। किसानों के लिए एक नहीं अनेकों मौके मिलेंगे, हमारा लक्ष्य है। अभी हमारे किसानों ने रिकॉर्ड उत्पादन किया है, तो एक उत्पादन बढ़े और किसानों की आय भी तेजी से बढ़े। किसान, गांव के गरीब भाई बहन, मेरी जितनी लाड़की बहनाएं हैं, लाडली दीदियां हैं, वो और समृद्ध हो और हम उनकी और ठीक ढंग से सेवा कर पाएं, यही प्रार्थना उनके चरणों में की है। भारत पाकिस्तानयोः राजनयिकवाहिनीनां माध्यमेन परमाणुप्रतिष्ठानानाम् अथ सुविधानां सूचेः आदानप्रदानं कृतं गतम्। एतत् सूच्यादानप्रदानं द्वयोः देशयोः मध्ये कृतं गतं सन्ध्यनुगुणं समाचरितमस्ति, यस्य उद्देश्यं परस्परं देशयोः परमाणुप्रतिष्ठानेषु आक्रमणस्य प्रतिबन्धावादनम् अस्ति। उक्तसूचना भारतीय विदेश मन्त्रालयेन प्रकाशिता। अवधेयं यत् भारत पाकिस्तान मध्यं परमाणुप्रतिष्ठानानाम् अथ परमाणुसुविधानाम् आदानप्रदानम् अभिलक्ष्य गतशताब्द्याः 88तमे वर्षे डिसेम्बर् मासान्ते सन्धिः समाचरितः आसीत्, यद्धि गतशताब्द्याः एव 91तमे वर्षे जनवरी मासस्य 27 दिनाङ्के प्रवर्तितः आसीत्। एतस्य सन्धेः अनुसारं देशद्वयमपि प्रतिवर्षं जानवरी मासस्य प्रथमे दिनाङ्के निज निज परमाणुप्रतिष्ठानानां सुविधां च सूचनाप्रदानं करोति इति। विज्ञानप्रौद्योगिकी मन्त्रालयः अथ पृथ्वी विज्ञानमन्त्रालयः गतवर्षस्य उपलब्धीः समाश्रित्य पत्रकारसम्मेलनं विहितवन्तौ। एतस्मिन् आयोजने केन्द्रीयमन्त्री जितेन्द्र सिंहः उक्तवान् यत् वैज्ञानिकानुसन्धानपरिषद् देशस्य विकासम् इतोपि सुदृढं करोति इति। The technology was developed by the CSIR Institute in Mysuru, which is the Central Food Research Technology Institute, something like that. Yeah. And now we are also trying to apply the same experience on developing other food products. So that is one of the beautiful examples of Swadeshi coming home. So it's Videshi adopting Swadeshi. And that is what is McDonald offering you in different preparations of the millet. केन्द्रीय स्वास्थ्य मंत्री जेपी नड्डा इत्येषः राजस्थान महाराष्ट्र राज्ययोः स्वास्थ्य मन्त्रिभिः साकं समीक्षागतम् उच्चस्तरीयोपवेशनं साधितवान्। उपवेशनावधौ असौ अल्पमूल्येषु उपलब्धाः स्वास्थ्यसुविधाः आलक्ष्य राज्यप्रशासनानां प्रयासान् प्रशंसितवान्। एतेन साकमेव जेपी नड्डा इत्येषः जनौषधिकेन्द्राणाम् अथ अमृत औषधालयानां विस्तारे सविशेषं कथितवान् यत् एतादृश्या सुविधया सामान्यजनताः लाभान्विताः भवेयुः इति। उत्तरप्रदेशस्थिते प्रयागराजे अद्य प्रभृति पवित्रं पुण्यदायकं च माघमेलकं समारभते। जनवरी मासस्य 3 दिनाङ्कात् फेब्रुवरी मासस्य 15 दिनाङ्कं यावत् जायमाने एतस्मिन् मेलके अद्य श्रद्धालवः सम्बद्धं प्रथमस्नानं कुर्वन्ति। हिन्दूपञ्चाङ्गानुसारम् इदं माघमेलकम् अत्यन्तं पुण्यदायकम् अथ पवित्रम् आचर्यते। आध्यात्मिकदृशा एतस्मिन् मेलके कृतं स्नानं जपतपदृशा अतिमहत्त्वपूर्णं भवति इति। साहित्य संस्कृति विचाराणां महाकुंभः शब्दोत्सव नाम्ना ह्यः प्रभृति दिल्ली स्थिते मेजर ध्यानचंद राष्ट्रीय क्रीडांगणे समारब्धः।
त्रिदिवसीयस्य एतस्य दिल्ली शब्दोत्सवस्य उद्घाटनं दिल्ल्याः मुख्यमन्त्रिपदासीना रेखा गुप्ता इत्यसौ अकरोत्। तत्रैव कार्यक्रमस्य अध्यक्षता राष्ट्रीय स्वयंसेवक संघस्य अखिल भारतीय प्रचारप्रमुखेण सुनीलाम्बेकरवर्येण निर्व्यूढा। एतस्मिन् अवसरे केन्द्रीय मार्ग परिवहन राजमार्ग राज्यमन्त्री हर्ष मल्होत्राः, दिल्ली प्रशासने कला संस्कृति मंत्री कपिल मिश्रः, दिल्ली शब्दोत्सवस्य संयोजकः हर्षवर्धन त्रिपाठी अथ सुरुचि प्रकाशनस्य अध्यक्षः राजीव तुलिवर्यः च समुपस्थिताः आसन्। कार्यक्रमस्य एतस्य आयोजनं दिल्ली प्रशासनस्य कला संस्कृति भाषा विभागेन अथ सुरुचि प्रकाशनेन योगपत् कृतमस्ति। एतस्य उद्देश्यं भारतीय संस्कृतेः साहित्यस्य च समागमः अस्ति। एतस्मिन् आयोजने अतिथयः तावत् भारतीय संस्कृतेः अथ शब्दशक्तेः महत्तां प्रतिपादितवन्तः। भारतीय संस्कृतेः च लघुस्वरूपमत्र शब्दोत्सवे दृश्यमानम् इत्यपि अतिथयः उद्धृतवन्तः। दिल्ली में यह महोत्सव सच में भारतीय विविधता का परिचायक है। 40 पुस्तकों का विमोचन इस कार्यक्रम में होना हमारे साहित्य को और हमारे विचारों को मजबूत करने की दिशा में बहुत सुंदर प्रयास है। शब्दों के माध्यम से ही पूरा खेल दुनिया में चल रहा है। ये शब्द में ताकत भी बहुत होती है। अगर सही दिशा में जाए, अगर गलत दिशा में जाए तो वो विध्वंस करता है, और सही दिशा में जाए तो वो जीवन का उत्सव बनता है। वही मुझे लगता है शब्दोत्सव का हमारा अर्थ है। ये भारत की संस्कृति का वो एक लघु रूप यहां पर प्रदर्शित किया जा रहा है जो कि विश्व की सबसे प्राचीनतम और विश्व की आज भी सबसे समृद्ध संस्कृति है। सऊदी अरब देशेन यमन इत्यत्र वायवीयम् आक्रमणं कृतं। तावत् एतस्मिन् जाते आक्रमणे UAE इत्येतस्य समर्थकबलेभ्यः 7 योद्धॄणां मृत्युः अभवत्। 20 च तत्र व्रणिताः सन्ति। तावत् एतस्मिन् हि क्षेत्रे आक्रमणानन्तरं संघर्षस्थितिः अतिगभीरा जाता इति। भारतीय महिला हॉकी दलं नूतनं मुख्य प्रशिक्षकं प्राप्नोत्। नीदरलैंड देशीयः सोर्ड मारिने इत्यसौ द्वितीयवारं भारतीय दलेन सह युक्तः जातः। प्रथम कार्यकालावधौ पूर्वं भारतीय दलेन ऐतिहासिकं प्रदर्शनं कृतमासीत् इत्यपि अवधानयोग्यम्। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।